विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोः परां प्रेयसीं तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवजुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम् बरली ओं नमो वेंकटेशाय श्री वेंकटेशाय नमः ओं श्रीनिवासाय नमः ओं लक्ष्मीपतये नमः ओं अनामजाय नमः ओं अमृतांशाय नमः ओं जगद्वन्द्याय नमः ओं गोविन्दाय नमः ओं शाश्वताय नमः ओं प्रभवे नमः ओं शेषाद्रिनिलयाय नमः ओं देवाय नमः ओं केशवाय नमः ओं मधुसूदनाय नमः ओं अमृताय नमः ओं माधवाय नमः ओं श्रीकृष्णाय नमः ओं श्रीहरये नमः ओं ज्ञानपञ्जराय नमः ओं श्रीवत्सवक्षसे नमः ओं सर्वेशाय नमः ओं गोपालाय नमः ओं पुरुषोत्तमाय नमः ओं गोपीश्वराय नमः ओं परञ्ज्योतिषे नमः ओं वैकुण्ठपतये नमः ओं अव्ययाय नमः ओं सुधातरवे नमः ओं यादवेन्द्राय नमः ओं नित्ययौवनरूपपते नमः ओं चतुर्वेदात्मकाय नमः ओं विष्णवे नमः ओं अच्युताय नमः ओं पद्मिनीप्रियाय नमः ओं धरापतये नमः ओं सुरपतये नमः ओं निर्मलाय नमः ओं देवपूजिताय नमः ओं चतुर्भुजाय नमः ओं त्रिधाम्ने नमः ओं त्रिगुणाश्रजाय नमः ओं निर्विकल्पाय नमः ओं निष्कलङ्काय नमः ओं निरान्तकाय नमः ओं निरञ्जनाय नमः ओं निराभासाय नमः ओं सत्यतृप्ताय नमः ओं निरुपद्रवाय नमः ओं निर्गुणाय नमः ओं गदाधराय नमः ओं शार्ङ्गपाणये नमः ओं नन्दकने नमः ओं शङ्खधारकाय नमः ओं अनेकमूर्तये नमः ओं अव्यक्ताय नमः ओं कटिहस्ताय नमः ओं वरप्रदाय नमः ओं अनेकात्मने नमः ओं दीनबन्धवे नमः ओं आर्तलोकाभयप्रदाय नमः ओं आकाशराज वरदाय नमः ओं योगिहृत्पद्ममन्दिराय नमः ओं दामोदराय नमः ओं करुणाकराय नमः ओं जगत्पालाय नमः ओं पापघ्नाय नमः ओं भक्तवत्सलाय नमः ओं त्रिविक्रमाय नमः ओं शिंशुमाराय नमः ओं जटामकुटशोभिताय नमः ओं शङ्खमध्योल्लसन्मञ्जुकिङ्किण्याध्यगरण्डकाय नमः ओं नीलमेघश्यामतरवे नमः ओं बिल्वपत्रार्चनप्रियाय नमः ओं जगद्व्यापिने नमः ओं जगत्कर्तरे नमः ओं जगत्साक्षिणे नमः ओं जगत्पतये नमः ओं चिन्तितार्थप्रदायकाय नमः ओं जिष्टवे नमः ओं दाशार्हाय नमः ओं दशरूपपते नमः ओं देवकीनन्दनाय नमः ओं शौरजे नमः ओं हजग्रीवाय नमः ओं कन्याश्रवणतारेज्याय नमः ओं पीताम्बरधराय नमः ओं अनघाय नमः ओं वनमालिने नमः ओं पद्मनाभाय नमः ओं मृगयासक्तमानसाय नमः ओं अश्वारूढाय नमः ओं खड्गधारणे नमः ओं धनार्जनसमुत्सुकाय नमः ओं लक्ष्मी नमः ओं नित्यपुष्टाजी नमः ओं मङ्गलप्रदाजी नमः ओं सर्वेश्वरजकारणाजी नमः धूपमाघ्रापजामि वनस्पत्युद्भवैर्दिव्यैर्नानागन्धैः सुरञ्जितः आघ्रेजः सर्वदेवानां धूपोऽयं प्रतिगृह्यतां लक्ष्मीपद्मावती समेत वेङ्कटेशमान्दुरदं दूर्वामः दिव्यपरिमलधूपमाग्रापयामि साक्षितप्रत्यक्षं दर्शयामि धूपदीपान्तां दुर्वयामि यदा भगवतः नैवेद्यं निवेदयामि ओम ओम या फलिनीर्या फला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्वगुंहसाः फलं मनोरथफलं जीवपुत्रप्रवर्धनं यस्मात् तस्मात् शिवं मेच्छा अतः शान्तिं प्रयच्छ मे लक्ष्मी पद्मावती समेत वेंकटेश्वर स्वामिने नमः नारिकेल सहित विविध अमृतफलं निवेदयामि श्रियः कल्याणनिधये निधयेऽग्निनाम् श्रीगणनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी सविभ्रमालोकशुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्
मंगलाशासनपरेमदाचार्य पुरोगमैः सर्वैश्वपूर्वैराजायै शत्रुधायास्तु मङ्गलम् मंगलं कौसलेन्द्राय महनीय गुणात्मने चक्रवर्ति तनोजाय सर्वभौमाय मङ्गलम् लक्ष्मी ఏడుకొండలవాడ వెంకరమణ గోవింద గో లక్ష్మీ వెంకరమణ గోవింద గోవింద नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् महादेवे च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री महावेंकटेश्वर स्वामिने नमः तो पादारविन्दयो यदाशक्ति सुवर्ण दिव्य मंत्र पुष्पांजलिं समर्पयामि सर्व अपराध नमस्कारान् समर्पयामि బొట్టే వస్తారు సార్ వాళ్ళకు 8:51 క్లాప్ ఇవ్వాలి కదా నంబర్ వచ్చేయాలి ఇప్పుడే వచ్చేయాలి అన్న బొట్టు పెట్టండి సాయి గారు ఇంకొకండి సాయి గారు బొట్టు తీసుకో కెమెరాకి స్వాములందరూ కూడా వెనకొచ్చండి స్వాము కొందరు వెనకొచ్చండి అందరు వెనకొచ్చండి అన్న నువ్వు కూడా ओम युवं वस्त्राणि पीमसामसाथे युवोरच्छिद्रामन्तमोह सर्गाः अवातिरतमनृतानि विस्पर्तेन मित्रावरुणासचेथे शतं जीव शरदो वर्धमान इत्यभिनिगमो भवति शतमिति शतन्ति दीर्घमायुर्मरुतजेनावर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतन्ति दीर्घमायुः यशस्विनयसेमवर्पजेन्द्रावते मम जते मिहावः अयं मूर्धा परमेष्टे तवच्चास्तमानानामुत्तम श्लोकोऽस्तु सहस्रशेन च पुरुषः सहस्राक्ष सहस्रपात् तपोमिं विश्वतो वृत्वा हत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगो सर्वम् यद्भूतं यच्च भव्यं तथामृतत्वश्चेशानः यदन्नेनातिरोहति एतावानश्च महिमा अतोऽयागुश्चपूरुषः पालोश्च विश्वभूतानि त्रिपादश्चामृतं दिवि त्रिपादोत्तपदे पुरुषः पालो देहा भवात् पुनः ततो विश्वं जक्रामत् साधना